श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सिद्धिर्वेयं परा हि स्यात् सिद्धिर्वेयं परा हि स्यात् इत्यमन्यत मारुतिः इत्यमन्यत मारुतिः। सिद्धिर्वेयं परा हि स्यात् सिद्धिर्वेयं परा हि स्यात् इत्यमन्यत मारुतिः इत्यमन्यत मारुतिः। प्रध्यायत इवापश्यत् प्रध्यायतैवापश्यत् प्रदीपांस्तत्र काञ्चनान् प्रदीपांस्तत्र काञ्चनान्। प्रध्यायत इवापश्यत् प्रध्यायतैवापश्यत् प्रदीपांस्तत्र काञ्चनान् प्रदीपांस्तत्र काञ्चनान्। सिद्धिर्वेयं परा हि स्यात् इत्यमन्यत मारुतिः। प्रध्यायतैवापश्यत् प्रदीपांस्तत्र काञ्चनान्। धूर्तानिव महाधूर्तैः धूर्तानिव महाधूर्तैः देवनेन पराजितान् देवनेन पराजितान्। धूर्तानिव महाधूर्तैः धूर्तानिव महाधूर्तैः देवनेन पराजितान् देवनेन पराजितान्। दीपानां च प्रकाशेन दीपानां च प्रकाशेन तेजसा रावणस्य च तेजसा रावणस्य च। दीपानां च प्रकाशेन दीपानां च प्रकाशेन तेजसा रावणस्य च तेजसा रावणस्य च। धूर्तानिव महाधूर्तैः देवनेन पराजितान्। दीपानां च प्रकाशेन तेजसा रावणस्य च। अर्चिर्भिर्भूषणानां च अर्चिर्भिर्भूषणानां च प्रदीप्ते वाभ्यमन्यत प्रदीप्ते वाभ्यमन्यत। अर्चिर्भिर्भूषणानां च अर्चिर्भिर्भूषणानां च प्रदीप्ते वाभ्यमन्यत प्रदीप्ते वाभ्यमन्यत। ततो पश्यत् कुथासीनम् ततो पश्यत् कुतासीनम् नानावर्णाम्बरस्रजम् नानावर्णाम्बरस्रजम्। ततो पश्यत् कुथासीनम् ततो पश्यत् कुतासीनम् नानावर्णाम्बरस्रजम् नानावर्णाम्बरस्रजम्। अर्चिर्भिर्भूषणानां च प्रदीप्ते वाभ्यमन्यत। ततो पश्यत् कुतासीनम् नानावर्णाम्बरस्रजम्। सहस्रं वरनारीणां सहस्रं वरनारीणां नानावेशविभूषितम् नानावेशविभूषितम्। सहस्रं वरनारीणां सहस्रं वरनारीणां नानावेशविभूषितम् नानावेशविभूषितम्। परिवृत्तेर्धरात्रे तु परिवृत्तेर्धरात्रे तु पाननिद्रावशं गतम् पाननिद्रावशं गतम्। परिवृत्तेर्धरात्रे तु परिवृत्तेर्धरात्रे तु पाननिद्रावशं गतम् पाननिद्रावशं गतम्। सहस्रं वरनारीणां नानावेशविभूषितम् परिवृत्तेर्धरात्रे तु पाननिद्रावशं गतम्। क्रीडित्वोपरतं रात्रौ क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा प्रसुप्तं बलवत्तदा। क्रीडित्वोपरतं रात्रौ क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा प्रसुप्तं बलवत्तदा। तत्प्रसुप्तं विरुरुचे तत्प्रसुप्तं विरुरुचे निशब्दान्तरभूषणम् निशब्दान्तरभूषणम्। तत्प्रसुप्तं विरुरुचे तत्प्रसुप्तं विरुरुचे निशब्दान्तरभूषणम् निशब्दान्तरभूषणम्। क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा
तत्प्रसुप्तम् विरुरुचे निशब्दान्तरभूषणम् निशब्दहंसभ्रमरम् निशब्दहंसभ्रमरम् यथा पद्मवनं महत् यथा पद्मवनम् महत् निशब्दहंसभ्रमरम् निशब्दहंसभ्रमरम् यथा पद्मवनं महत् यथा पद्मवनम् महत् तासां संवृतदन्तानि तासाम् संवृतदन्तानि मीलिताक्षाणि मारुतिः मीलिताक्षाणि मारुतिः तासां संवृतदन्तानि तासाम् संवृतदन्तानि मीलिताक्षाणि मारुतिः मीलिताक्षाणि मारुतिः निशब्दहंसभ्रमरम् यथा पद्मवनम् महत् तासाम् संवृतदन्तानि मीलिताक्षाणि मारुतिः अपश्यत् पद्मगन्धीनि अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम् वदनानि सुयोषिताम् अपश्यत् पद्मगन्धीनि अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम् वदनानि सुयोषिताम् प्रबुद्धानीव पद्मानि प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये तासाम् भूत्वा क्षपाक्षये प्रबुद्धानीव पद्मानि प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये तासाम् भूत्वा क्षपाक्षये अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम् प्रबुद्धानीव पद्मानि तासाम् भूत्वा क्षपाक्षये पुनः संवृतपत्राणि पुनः संवृतपत्राणि रात्राविव बभुस्तदा रात्राविव बभुस्तदा पुनः संवृतपत्राणि पुनः संवृतपत्राणि रात्राविव बभुस्तदा रात्राविव बभुस्तदा इमानि मुखपद्मानि इमानि मुखपद्मानि नियतं मत्तषट्पदाः नियतं मत्तषट्पदाः इमानि मुखपद्मानि इमानि मुखपद्मानि नियतं मत्तषट्पदाः नियतं मत्तषट्पदाः पुनः संवृतपत्राणि रात्राविव बभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव फुल्लानि अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः प्रार्थयन्ति पुनः पुनः अम्बुजानीव फुल्लानि अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः प्रार्थयन्ति पुनः पुनः इति चामन्यत श्रीमान् इति सामन्यतः श्रीमान् उपपत्या महाकपिः उपपत्या महाकविः इति चामन्यत श्रीमान् इति सामन्यतः श्रीमान् उपपत्या महाकपिः उपपत्या महाकपिः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति सामन्यतः श्रीमान् उपपत्या महाकपिः मेने हि गुणतस्तानि मेने हि गुणतस्तानि समानि सलिलोद्भवैः समानि सलिलोद्भवैः मेने हि गुणतस्तानि मेने हि गुणतस्तानि समानि सलिलोद्भवैः समानि सलिलोद्भवैः सा तस्य शुशुभेशाला सा तस्य शुशुभेशाला ताभिस्त्रीभिर्विराजिता ताभिः स्त्रीभिर्विराजिता सा तस्य शुशुभेशाला सा तस्य शुशुभेशाला ताभिस्त्रीभिर्विराजिता ताभिः स्त्रीभिर्विराजिता मेने हि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभेशाला ताभिः स्त्रीभिर्विराजिता शारदीव प्रसन्नाद्यौः शारदीव प्रसन्नाद्यौः ताराभिरभिशोभिता ताराभिरभिशोभिता शारदीव प्रसन्नाद्यौः शारदीव प्रसन्नाद्यौः ताराभिरभिशोभिता ताराभिरभिशोभिता स च ताभिः परिवृतः सजताभिः परिवृतः
शुशुभे राक्षसाधिपः शुशुभे राक्षसाधिपः स च ताभिः परिवृतः सचताभिः परिवृतः शुशुभे राक्षसाधिपः शुशुभे राक्षसाधिपः शारदीव प्रसन्नाद्यौः ताराभिरविशोभिता सचताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपति श्रीमान् यदा ह्युडुपति श्रीमान् ताराभिरभिसंवृतः ताराभिरविसंवृतः यथा ह्युडुपति श्रीमान् यथा ह्युडुपति श्रीमान् ताराभिरभिसंवृतः ताराभिरविसंवृतः याश्च वन्तेऽम्बरा ताराः याश्च वन्तेऽम्बरा ताराः पुण्यशेषसमावृताः पुण्यशेषसमावृताः याश्च वन्तेऽम्बरा ताराः याश्च वन्तेऽम्बरा ताराः पुण्यशेषसमावृताः पुण्यशेषसमावृताः यथा ह्युडुपति श्रीमान् ताराभिरविसंवृतः याश्च वन्तेऽम्बरा ताराः पुण्यशेषसमावृताः इमास्ता सङ्गता कृत्स्ना इमासा सङ्गता कृत्स्ना इति मेने हरिस्तदा इति मेने हरिस्तदा इमास्ता सङ्गता कृत्स्ना इमासा सङ्गता कृत्स्ना इति मेने हरिस्तदा इति मेने हरिस्तदा ताराणामिव सुव्यक्तम् ताराणामिव सुव्यक्तम् महतीनां शुभार्चिषाम् महतीनां शुभार्चिषाम् ताराणामिव सुव्यक्तम् ताराणामिव सुव्यक्तम् महतीनां शुभार्चिषाम् महतीनां शुभार्चिषाम् इमासा सङ्गता कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तम् महतीनां शुभार्चिषाम् प्रभावर्णप्रसादाश्च प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् विरेजुस्तत्र योषिताम् प्रभावर्णप्रसादाश्च प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् विरेजुस्तत्र योषिताम् व्यावृत्तकचपीनस्रक् व्यावृत्तकचपीनस्र प्रकीर्णवरभूषणाः प्रकीर्णवरभूषणाः व्यावृत्तकचपीनस्रक् व्यावृत्तकचपीनस्र प्रकीर्णवरभूषणाः प्रकीर्णवरभूषणाः प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तकचपीनस्र प्रकीर्णवरभूषणाः पानव्यायामकालेषु पानव्यायामकालेषु निद्रापहृतचेतसः निद्रापहृतचेतसः पानव्यायामकालेषु पानव्यायामकालेषु निद्रापहृतचेतसः निद्रापहृतचेतसः व्यावृत्ततिलकाश्चेत् व्यावृत्ततिलकाश्चेत् काश्चित् उद्भ्रान्तनूपुराः काचित् उद्भ्रान्तनूपुराः व्यावृत्ततिलकाश्चेत् व्यावृत्ततिलकाश्चेत् काश्चित् उद्भ्रान्तनूपुराः काचित् उद्भ्रान्तनूपुराः पानव्यायामकालेषु निद्रापहृतचेतसः व्यावृत्ततिलकाश्चित् काचित् उद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च पार्श्वे गलितहाराश्च काश्चित् परमयोषितः काचित् परमयोषितः पार्श्वे गलितहाराश्च पार्श्वे गलितहाराश्च काश्चित् परमयोषितः काचित् परमयोषितः मुक्ताहारावृताश्चान्याः मुक्ताहारावृताश्चान्याः काश्चित् विस्रस्तवाससः काचित् विस्रस्तवाससः मुक्ताहारावृताश्चान्याः मुक्ताहारावृताश्चान्याः काश्चित्
काश्चिद्विस्रस्तवाससः काश्चिद्विस्रस्तवाससः पार्श्वे गलितहाराश्च काश्चित् परमयोषितः मुक्ताहारावृताश्चान्याः काश्चिद्विस्रस्तवाससः व्याविद्धरशनादामाः व्याविद्धरशनादामाः किशोर्य इव वाहिताः किशोर्य इव वाहिताः व्याविद्धरशनादामाः व्याविद्धरशनादामाः किशोर्य इव वाहिताः किशोर्य इव वाहिताः अकुण्डलधराश्चान्या अकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः विच्छिन्नमृदितस्रजः अकुण्डलधराश्चान्या अकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः विच्छिन्नमृदितस्रजः व्याविद्धरशनादामाः किशोर्य इव वाहिताः अकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिता फुल्ला गजेन्द्रमृदिता फुल्ला लता इव महावने लता इव महावने गजेन्द्रमृदिता फुल्ला गजेन्द्रमृदिता फुल्ला लता इव महावने लता इव महावने चन्द्रांशुकिरणाभाश्च चन्द्रांशुकिरणाभाश्च हाराकाशांश्चिदुत्कटाः हाराकाशांश्चिदुत्कटाः चन्द्रांशुकिरणाभाश्च चन्द्रांशुकिरणाभाश्च हाराकाशांश्चिदुत्कटाः हाराकाशांश्चिदुत्कटाः गजेन्द्रमृदिता फुल्ला लता इव महावने चन्द्रांशुकिरणाभाश्च हाराकाशांश्चिदुत्कटाः हंसा इव बभुः सुप्ताः हंसा इव बभुः सुप्ताः स्तनमध्येषु योषिताम् स्तनमध्येषु योषिताम् हंसा इव बभुः सुप्ताः हंसा इव बभुः सुप्ताः स्तनमध्येषु योषिताम् स्तनमध्येषु योषिताम् अपरासां च वैडूर्याः अपरासां च वैडूर्याः कादम्बा इव पक्षिणः कादम्बा इव पक्षिणः अपरासां च वैडूर्याः अपरासां च वैडूर्याः कादम्बा इव पक्षिणः कादम्बा इव पक्षिणः हंसा इव बभुः सुप्ताः स्तनमध्येषु योषिताम् अपरासां च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासाम् हेमसूत्राणि चान्यासाम् चक्रवाका इवाभवन् चक्रवाका इवाभवन् हेमसूत्राणि चान्यासाम् हेमसूत्राणि चान्यासाम् चक्रवाका इवाभवन् चक्रवाका इवाभवन् हंसकारण्डवाकीर्णाः हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः चक्रवाकोपशोभिताः हंसकारण्डवाकीर्णाः हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः चक्रवाकोपशोभिताः हेमसूत्राणि चान्यासाम् चक्रवाका इवाभवन् हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः आपगा इव तारेजुः आपगा इव तारेजुः जघनै पुलिनैरिव जगनै पुलिनैरिव आपगा इव तारेजुः आपगा इव तारेजुः जघनै पुलिनैरिव जगनै पुलिनैरिव किङ्किणीजालसङ्काशाः किङ्किणीजालसङ्काशाः ताहेम विपुलाम्बुजाः ताहेम विपुलाम्बुजाः किङ्किणीजालसङ्काशाः किङ्किणीजालसङ्काशाः ताहेम विपुलाम्बुजाः ताहेम विपुलाम्बुजाः आपगा इव तारेजुः जगनै पुलिनैरिव किङ्किणीजालसङ्काशाः
ताहेम विपुलाम्बुजाः भावग्राहा यशस्तीराः भावग्राहा यशस्तीराः सुप्ता नद्य इवा बभुः सुप्ता नद्य इवा बभुः भावग्राहा यशस्तीराः भावग्राहा यशस्तीराः सुप्ता नद्य इवा बभुः सुप्ता नद्य इवा बभुः मृदुष्वङ्गेषु कासांचित् मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः कुचाग्रेषु च संस्थिताः मृदुष्वङ्गेषु कासांचित् मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः कुचाग्रेषु च संस्थिताः भावग्राहा यशस्तीराः सुप्ता नद्य इवा बभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव बभूवुर्भूषणानीव शुभाभूषणराजयः शुभाभूषणराजयः बभूवुर्भूषणानीव बभूवुर्भूषणानीव शुभाभूषणराजयः शुभाभूषणराजयः अंशुकान्ताश्च कासांचित् अंशुकान्ताश्च कासाञ्चित् मुखमारुतकम्पिताः मुखमारुतकम्पिताः अंशुकान्ताश्च कासांचित् अंशुकान्ताश्च कासाञ्चित् मुखमारुतकम्पिताः मुखमारुतकम्पिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चित् मुखमारुतकम्पिताः उपर्युपरि वक्त्राणाम् उपर्युपरि वक्त्राणाम् व्याधुयन्ते पुनः पुनः व्याधुयन्ते पुनः पुनः उपर्युपरि वक्त्राणाम् उपर्युपरि वक्त्राणाम् व्याधुयन्ते पुनः पुनः व्याधुयन्ते पुनः पुनः तापताका इवोद्धूताः तापताका इवोद्धूताः पत्नीनां रुचिरप्रभाः पत्नीनां रुचिरप्रभाः तापताका इवोद्धूताः तापताका इवोद्धूताः पत्नीनां रुचिरप्रभाः पत्नीनां रुचिरप्रभाः उपर्युपरि वक्त्राणाम् व्याधूयन्ते पुनः पुनः तापताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णासु वर्णानाम् नानावर्णासु वर्णानाम् वक्त्रमूलेषु रेजिरे वक्त्रमूलेषु रेजिरे नानावर्णासु वर्णानाम् नानावर्णासु वर्णानाम् वक्त्रमूलेषु रेजिरे वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासांचित् ववल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषाम् कुण्डलानि शुभार्चिषाम् ववल्गुश्चात्र कासांचित् ववल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषाम् कुण्डलानि शुभार्चिषाम् नानावर्णासु वर्णानाम् वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषाम् मुखमारुतसम्पर्कात् मुखमारुतसम्पर्कात् मन्दं मन्दं सुयोषिताम् मन्दं मन्दं सुयोषिताम् मुखमारुतसम्पर्कात् मुखमारुतसम्पर्कात् मन्दं मन्दं सुयोषिताम् मन्दं मन्दं सुयोषिताम् शर्करासवगन्धैश्च शर्करासवगन्धैश्च प्रकृत्या सुरभिः सुखः प्रकृत्या सुरभिः सुखः शर्करासवगन्धैश्च शर्करासवगन्धैश्च प्रकृत्या सुरभिः सुखः प्रकृत्या सुरभिः सुखः
मुखमारुतसम्पर्कात् मन्दम् मन्दम् सुयोषिताम् शर्करासवगन्धैश्च प्रकृत्यासुरभिः सुखः तासां वदन निःश्वासः तासाम् वदन निःश्वासः सिषेवे रावणं तदा सिषेवे रावणम् तदा तासां वदन निःश्वासः तासाम् वदन निःश्वासः सिषेवे रावणं तदा सिषेवे रावणम् तदा रावणानन शङ्काश्च रावणानन शङ्काश्च काश्चिद्रावणयोषितः काचिद्रावणयोषितः रावणानन शङ्काश्च रावणानन शङ्काश्च काश्चिद्रावणयोषितः काचिद्रावणयोषितः तासाम् वदन निःश्वासः सिषेवे रावणम् तदा रावणानन शङ्काश्च काचिद्रावणयोषितः मुखानि स्म सपत्नीनाम् मुखानि स्म सपत्नीनाम् उपाजिघ्रन् पुनः पुनः उपाजिघ्रन् पुनः पुनः मुखानि स्म सपत्नीनाम् मुखानि स्म सपत्नीनाम् उपाजिघ्रन् पुनः पुनः उपाजिघ्रन् पुनः पुनः अत्यर्थं सक्तमनसो अत्यर्थम् सक्तमनसो रावणेता वरस्त्रियः रावणेता वरस्त्रियः अत्यर्थं सक्तमनसो अत्यर्थम् सक्तमनसो रावणेता वरस्त्रियः रावणेता वरस्त्रियः मुखानि स्म सपत्नीनाम् उपाजिघ्रन् पुनः पुनः अत्यर्थम् सक्तमनसो रावणेता वरस्त्रियः अस्वतन्त्रा सपत्नीनाम् अस्वतन्त्रा सपत्नीनाम् प्रियमेवाचरंस्तदा प्रियमेवाचरम् सदा अस्वतन्त्रा सपत्नीनाम् अस्वतन्त्रा सपत्नीनाम् प्रियमेवाचरंस्तदा प्रियमेवाचरम् सदा बाहूनुपनिधायान्याः बाहूनुपनिधायान्याः पारिहार्यविभूषितान् पारिहार्यविभूषितान् बाहूनुपनिधायान्याः बाहूनुपनिधायान्याः पारिहार्यविभूषितान् पारिहार्यविभूषितान् अस्वतन्त्रा सपत्नीनाम् प्रियमेवाचरम् सदा बाहूनुपनिधायान्याः पारिहार्यविभूषितान् अंशुकानि च रम्याणि अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे प्रमदास्तत्र शिशिरे अंशुकानि च रम्याणि अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्याः अन्या वक्षसि चान्यस्याः तस्या काश्चित् पुनर्भुजम् तस्या काचित् पुनर्भुजम् अन्या वक्षसि चान्यस्याः अन्या वक्षसि चान्यस्याः तस्या काश्चित् पुनर्भुजम् तस्या काचित् पुनर्भुजम् अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्याः तस्या काचित् पुनर्भुजम्